ନମସ୍କାର ଦର୍ଶକ ବନ୍ଧୁ, ଆଜି ହେଉଛି ଆମ ଟିଟୁର ଅନ୍ନପ୍ରାଶନ। ସେଥିପାଇଁ କିଛି ତା'ର ସଂସ୍କାରମୂଳକ କାର୍ଯ୍ୟ କରାଯିବ, ତ ସେଗୁଡ଼ାକ ଆଗକୁ ଅଛି, ଆପଣମାନେ ଦେଖିପାରିବେ। स्वाहा मम मुरारी त्रिपुरान्तकारी भानु शशिभूमि सुत बुधश्च गुरु च शुक्रः सूर्याकेतवः सर्वे ग्रहाः सन्ति कराववन्तु। स्वाहा। इदं नवग्रह इदं नमः। ॐ ईशान्यदेव सप्तदुरितानि सदाशिव यद्वदं तमाश्व स्वाहा। सन्ततमिदं नमः। नमस्कार। ॐ नमोऽस्तनन्ताय सहस्रमूर्तये सहस्रपादाखिशिरोरुवाये सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः, सहस्रकोटियुगधारिणे नमः। दुर्गा प्रचोदयात् स्वाहा। दुर्गादेव नमः। ओम अंजलि विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात् स्वाहा। ॐ देवीं वाचमद्र अनयन्त देवः तां विश्वरूपः पशवो वदन्ति मानो महेन्द्र उजन् द्वारं हिरण्यभाग अस्मानो उष्णदैतु स्वाहा। इदं वाचे इदं नमः। सावित्री श्री रुमासती सन्तु फलप्रदा ब्रह्मा विष्णु दर्श सूच्यादि सकलाग्रहाः सन्तु वेदमन्त्राः सकलमुखाः वेदमन्त्राः सकलमुखाः भूर्भुवस्सुः तस्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् ଏଇ ସୁକୁତି, ଆସ, ଆସିଲ ଟିକେ। ଟେନସନ ତ ଏମିତି ଥରେ ଧରିକି ଖୁଆଇଦେଲ। ଆସ ଇଆଡ଼କୁ। ଶାରୀରିକ ସ୍ୱାସ୍ଥ୍ୟବାନ ହେଉଛି ଏବଂ ବୈଚାରିକ। ଏତିକି ହେଇଦବ। ଇଏ ବଳୁଟି ହେଇଛି। ଗାୟତ୍ରୀ ମନ୍ତ୍ର କରିକି ସମସ୍ତେ ଓମ୍ ଭୂର୍ଭୁବଃ ସ୍ୱଃ। ଭିଡ଼ିଓଟିକୁ ଶେଷ ଯାଏଁ ଦେଖିଥିବାରୁ ବହୁତ ବହୁତ ଧନ୍ୟବାଦ।